Chapter 1, Sloka 22. Yavadeta niriksheham, Yavadeta niriksheham, Yavadeta niriksheham, Yodukamanavastithan, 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 Yavadeta niriksheham, योद्धुकामानवस्थितान् यावदेतान् निरीक्षेऽहम् योद्धुकामानवस्थितान् यावदेतान् निरीक्षेऽहम् योद्धुकामानवस्थितान् यावदेतान् निरीक्षेऽहम् योद्धुकामानवस्थितान् यावदेतान् निरीक्षेऽहम् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् कैर्मया सह योद्धव्यम् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे अस्मिन् रणसमुद्यमे अस्मिन् रणसमुद्यमे कैर्मया सह योद्धव्यम् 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 अस्मिन् रणसमुद्यमे यावदेतान् निरीक्षेऽहम् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.